श्रीघोरकष्टोद्धारणस्तोत्र। श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। त्वं नो माता त्वं पिताप्नोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं। त्रातारं न वीक्ष ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मानमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियन्तो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। त्वं नो माता त्वं पिताप्नोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं। त्रातारं न वीक्ष ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मानमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियन्तो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। त्वं नो माता त्वं पिताप्नोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं। त्रातारं न वीक्ष ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मानमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियन्तो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। त्वं नो माता त्वं पिताप्नोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। पापं तापं व्याधिमाधिं च दैन्यं। भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं न वीक्ष ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मा नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मा नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मा नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियन्तो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारिं सुकीर्ते घोरात् कष्टात् उद्धरास्मा नमस्ते। त्वं नो माता त्वं पिताप्नोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं न वीक्ष ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मा नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मा नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मा नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियन्तो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारिं सुकीर्ते घोरात् कष्टात् उद्धरास्मा नमस्ते। त्वं नो माता त्वं पिताप्नोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं न वीक्ष ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मा नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मा नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मा नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियन्तो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारिं सुकीर्ते घोरात् कष्टात् उद्धरास्मा नमस्ते। त्वं नो माता त्वं पिताप्नोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं न वीक्ष ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मा नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मा नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियन्तो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। त्वं नो माता त्वं पिताप्नोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं न वीक्ष ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मानमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियन्तो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। त्वं नो माता त्वं पिताप्नोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं न वीक्ष ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मानमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियन्तो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। त्वं नो माता त्वं पिताप्नोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं न वीक्ष ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मानमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियन्तो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मानमस्ते। त्वं नो माता त्वं पिताप्नोऽधिपस्त्वं। त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टात् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं न वीक्ष ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मा नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योपहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मा नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मा नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियन्तो भक्त्या स श्रीदत्तप्रियो भवेत्। इति श्रीमद्परमहंसपरिव्राजकाचार्य श्रीमद्वासुदेवानन्दसरस्वती स्वामी विरचितं घोरकष्टोद्धारणस्तोत्रं सम्पूर्णम्।